अपूर्ववस्तु। भवानीनगरे जयशीलः नाम कश्चित् महान् धनिकः आसीत्। तस्य जयपालः, विजयः, अजयः चेति त्रयः पुत्राः आसन्। वयसि, विद्यायां, स्वभावे वा तेषु अधिकः भेदः न आसीत्। ते त्रयः सहोदराः अपि अत्यन्तं बुद्धिशालिनः, परस्परं प्रीतिमन्तः च आसन्। तेषां मध्ये रहस्यम् एव न आसीत्, परन्तु एकं विषयं ते त्रयः अपि गोपितवन्तः आसन्। तेषां त्रयाणाम् अपि भवानीनगरस्य राजकुमार्यां निरुपमादेव्याम् अनुरागः आसीत्। कथञ्चित् सा एव परिणीतव्या इति त्रयाणाम् अपि सङ्कल्पः आसीत्। ते त्रयः सहोदराः प्रतिदिनं सायङ्काले प्रासादस्य पार्श्वे स्थितम् उद्यानं विहारार्थं गच्छन्ति स्म। तस्मिन् समये एव राजकुमारी निरुपमादेवी प्रासादस्य अट्टे इतस्ततः अटन्ती भवति स्म। कदाचित् सा वीणां वादयन्ती मधुरस्वरेण गायन्ती अपि भवति स्म। एतत् सर्वम् आसक्त्या पश्यन्तः अपि ते त्रयः राजकुमार्याः विषयं परस्परं तु न वदन्ति स्म। एवम् एव कालः अतीतः। एकदा जयशीलः स्वपुत्रान् आहूय उक्तवान्, पुत्राः, अहं वृद्धः जातः। मया सम्पादितया सम्पत्त्या एव भवद्भिः सुखेन जीवितुं शक्यते, परन्तु आत्मना सम्पादितेन धनेन यत् जीवनं क्रियते तत् पुरुषलक्षणम् इति उच्यते। तादृशम् उत्तमं जीवनं भवद्भिः करणीयम्। इदानीं भवन्तः विवाहवयस्काः जाताः। विवाहानन्तरं कुटुम्बं वर्धिष्यते। तत्कारणतः गच्छता कालेन सम्पत्तिः न्यूना भवेत्। अतः भवतः देशपर्यटनं कृत्वा धनसङ्ग्रहणं कृत्वा आगच्छन्तु। अनन्तरम् एव भवन्तः विवाहिताः भवन्तु, सुखेन जीवनं कुर्वन्तु च इति। पितुः वचनं पालयितुं ते त्रयः सहोदराः अपि एकस्मिन् शुभमुहूर्ते पितुः सकारात् किञ्चित् धनं स्वीकृत्य गृहतः उत्तरदिशि प्रयाणम् आरब्धवन्तः। दिनं यावत् प्रयाणं कृत्वा महावटनामकं रथोत्सवस्थानं प्राप्तवन्तः च। तस्मिन् रथोत्सवे ते सहोदराः आत्मना द्रष्टुं वस्तु क्रीतवन्तः। तस्मिन् दिने शिवरात्रिः आसीत्। अनन्तरदिने प्रातः अग्रिमवर्षे शिवरात्रिदिने अत्रैव परस्परं मेलिष्यामः इति निर्णयं कृत्वा ते त्रयः अपि तिसृषु दिक्षु प्रस्थितवन्तः। एवम् एव सप्ताहाः, मासाः च अतीताः। अग्रिमशिवरात्रिः अपि आगता। महावटरथोत्सवः अपि प्रचलन् आसीत्। विविधैः वाणिज्ञैः दूरदेशेभ्यः अपूर्ववस्तूनि अपि विक्रयणार्थम् आनीतानि आसन्। पूर्वतननिर्णयानुसारम् अजयः रथोत्सवस्थानम् आगतवान्। सः वर्षाभ्यन्तरे एव अधिकं धनं सङ्गृहीकृतवान् आसीत्। अतः अग्रजयोः आगमनात् पूर्वम् अल्पेन धनेन अपूर्वं किञ्चित् वस्तु क्रेतव्यम् इति निश्चितवान् सः बहूनि अपूर्ववस्तूनि दृष्टवान्। तत्र एकं निम्बुकम् आसीत्। तत् सामान्यं न आसीत्। तस्य वैशिष्ट्यम् आसीत् यत् यः कोऽपि येन केनापि रोगेण पीडितः अस्ति चेत् तत् फलं कर्तयित्वा रुग्णस्य मुखे तदीयः रसः स्थाप्यते चेत् रोगः अनुक्षणम् एव निवारितः भवति स्म। 1,000 नाणकानि दत्त्वा अजयः तत् फलं क्रीतवान्। अग्रजयोः प्रतीक्षां कुर्वन् तत्रैव उत्सवं पश्यन् स्थितवान्। विजयः अपि तत्र आगतवान्। तेन अपि अधिकं धनं सम्पादितम् आसीत्।
सः अपि किञ्चित् अपूर्वं वस्तु क्रीतवान्। तत् आसीत् एकः वस्त्रकटः। सः सामान्यः वस्त्रकटः न आसीत्। तस्य उपरि उपविश्य कुत्रापि गन्तुम् इच्छा कृता चेत् अनुक्षणम् एव गन्तुं शक्यते स्म। अनन्तरं ज्येष्ठः जयपालः तस्मिन् दिने एव प्रत्यागतवान्। तेन अपि अपारं धनं सङ्गृहीतम् आसीत्। सः अपि अपूर्ववस्तूनि दृष्टवान्। तत्र सः एकं दर्पणं दृष्टवान्। एतस्य मूल्यं कियत् इति आपणिकं पृष्टवान्। एतस्य मूल्यं 1,000 रजतनाणकानि इति उक्तवान् आपणिकः। एतत् श्रुत्वा जयपालः आश्चर्यचकितः। एतादृशस्य सामान्यदर्पणस्य मूल्य 1,000 रजतनाणकानि वा? एतस्य तादृशं वैशिष्ट्यं किम् अस्ति इति पृष्टवान् सः। तदा आपणिकः उक्तवान्, भोः, साधारणं रूपं द्रष्टुं योग्यः दर्पणः न एषः। भवान् यं कमपि स्मृत्वा यदि एतेन दर्पणेन पश्यति तर्हि तस्य मुखं दर्पणे दृश्यते इति। अनुक्षणम् एव जयपालः राजकुमार्याः निरुपमादेव्याः मुखं स्मृतवान्। ताम् एकवारं द्रष्टुम् इष्टवान् च। अतः सः आपणिकाय 1,000 रजतनाणकानि दत्त्वा दर्पणं क्रीतवान्। निरुपमादेवीं स्मरन् दर्पणेन तस्याः मुखं दृष्टवान्। अनुक्षणम् एव तस्य अत्यन्तं दुःखं जातम्। यतः दर्पणेन दृष्टा राजकुमारी रुग्णा आसीत्। वैद्यः तस्याः नाडीं दृष्ट्वा परीक्षां कुर्वन् आसीत्। तस्याः प्राणाः अपरक्षणे एव गच्छेयुः इति भासते स्म। शीघ्रं गत्वा सा द्रष्टव्या इति चिन्तितवान् जयपालः। किन्तु नगरं तु दूरे आसीत्। किं करणीयम् इति अजानन् जयपालः दुःखेन आपणतः बहिः आगतवान्। तावता विजयः तस्य पुरतः आगतवान्। अनुजं दृष्ट्वा जयपालः दर्पणेन राजकुमारीं दर्शयन्, पश्यतु विजय, राजकुमारी निरुपमादेवी आसन्नमरणा अस्ति। एतादृशसन्दर्भे वयम् अपि दूरे स्मः। इदानीम् अस्माभिः किं कर्तुं शक्यते इति अत्यन्तं दुःखेन पृष्टवान्। भवतः भयं मास्तु इति वदन् विजयः हस्ते स्थितं वस्त्रकटं भूमौ प्रसार्य एतस्य वस्त्रकटस्य उपरि उपविश्य, क्षणाभ्यन्तरे एव वयं राजकुमार्याः निरुपमादेव्याः समीपं गन्तुं शक्नुमः इति अग्रजम् उक्तवान्। एतस्मात् जयपालस्य उत्साहः द्विगुणितः जातः। प्रसारिते वस्त्रकटे उभौ अपि यावत् उपविष्टवन्तौ तावता अजयः तत्र आगतवान्। तदा विजयः, सम्भाषणार्थं समयः नास्ति इदानीं, राजकुमारीं प्राणसहितं द्रष्टुम् आवां गच्छन्तौ स्वः इति उक्तवान्। अजयः प्रतिवचनं किमपि अनुक्त्वा वस्त्रकटे उपविष्टवान्। अनुक्षणम् एव ते त्रयः अपि भवानीगिरे प्रासादे आसन्नमरणायाः राजकुमार्याः शय्यायाः पार्श्वे उपस्थिताः अभवन्। अजयः तस्याः समीपं गतवान्। स्वहस्ते स्थितं निम्बुकं कर्तयित्वा निष्पीड्य तस्य रसं राजकुमार्याः मुखे पातितवान् च। झटिति एव राजकुमार्याम् अनिरीक्षितं परिवर्तनं दृष्टम्। क्षणाभ्यन्तरे एव सा नेत्रे उद्घाट्य शय्यातः उत्थितवती। एतत् दृष्टवतां तत्र स्थितानां सर्वेषां नेत्राभ्याम् आनन्दाश्रूणि आगतानि। महाराजः महता सन्तोषेण प्रेम्णा च तेषां त्रयाणां सहोदराणां हस्तौ गृहीत्वा, महानुभावाः, मम पुत्रीम् उज्जीवयितुम् आगताः भवन्तः देवताः एव, न तु मानवाः। मम पुत्र्याः विवाहपर्यन्तं भवन्तः अत्रैव स्थित्वा मम आतिथ्यं स्वीकृत्य गच्छेयुः इति उक्तवान्।
त्रयः सहोदराः अपि एतत् वचनम् अङ्गीकृतवन्तः, परन्तु तत्र काचित् समस्या आसीत्। यः राजकुमार्याः रोगं निवारयति तेन सह राजकुमार्याः विवाहः निर्वर्तयिष्यते इति महाराजेन उद्घोषणं कारितम् आसीत्। एतस्मात् तेषु त्रिषु सहोदरेषु राजकुमार्याः विवाहः केन सह निर्वर्तनीयः इति राजा न ज्ञातवान्। अतः सः एतस्य निर्णयार्थं मन्त्रिणं पृष्टवान्। परन्तु एतेषां त्रयाणां कथां श्रुत्वा मन्त्रिणः भ्रमः जातः। एतेषु त्रिषु राजकुमारीं कः रक्षितवान्? जयपालेन दर्पणेन राजकुमारी यदि दृष्टा न स्यात् तर्हि निरुपमायाः रोगः न ज्ञातः स्यात्। विजयस्य वस्त्रकटस्य साहाय्यं यदि न स्यात् तर्हि समये आगमनं न जातं स्यात्। तथापि अजयस्य अपूर्वं निम्बुकं यदि न स्यात् तर्हि राजकुमार्याः रोगः न निवारितः स्यात्। इदानीं किं करणीयम् इति सर्वेषां चिन्ता अभवत्। भवतु, राजकुमारी केन परिणीतव्या इति भवन्तः एव निर्णयं स्वीकुर्वन्तु इति मन्त्री तान् सहोदरान् उक्तवान्। तदा तावत्पर्यन्तम् एकस्मिन् दिने अपि कलहम् अकृतवन्तः ते सहोदराः राजकुमार्याः परिणयार्थं कलहम् आरब्धवन्तः, परस्परं दोषारोपणं कृतवन्तः च। एतत् दृष्ट्वा मन्त्री महाराजम् उक्तवान्, महाप्रभो, तर्कशास्त्रज्ञाः एव एतत् परिहर्तुं शक्नुवन्ति, अतः तान् आहूय चर्चां कृत्वा निर्णयं स्वीकरिष्यामः इति। एतत् महाराजः अङ्गीकृतवान्। केषुचित् दिनेषु एव सभा आयोजिता। बहूनि दिनानि चर्चा प्राचलत्, परन्तु समस्यायाः परिहारः न ज्ञातः। अन्ते राजकुमारी निरुपमा एव एतस्याः समस्यायाः परिहारार्थम् अहम् एव मार्गं सूचयामि इति सर्वान् प्रार्थितवती। अस्माभिः परिहर्तुम् अशक्या समस्या एतया परिह्रियते वा इति सर्वे तार्किकाः आश्चर्यचकिततया तां दृष्टवन्तः। तदा राजकुमारी उक्तवती, भवतां चिन्तनम् एव अन्यत् अस्ति। मम प्राणरक्षणे कः समर्थः आसीत् इति भवन्तः चिन्तयन्तः सन्ति। एतस्मिन् विषये सर्वेपि समर्थाः एव, परन्तु एकं प्रमुखं विषयं भवन्तः विस्मृतवन्तः। सः च मम निमित्तं कः अधिकं त्यागं कृतवान् इति। जयपालस्य दर्पणेन, विजयस्य वस्त्रकटेन, अजयस्य निम्बुकेन च अहम् उज्जीविता, परन्तु जयपालस्य दर्पणः, विजयस्य वस्त्रकटः च तयोः समीपे एव इदानीम् अपि अस्ति। तयोः वस्तुनः उपयोगः यदा कदापि कर्तुं शक्यते, परन्तु अजयस्य निम्बुकप्रभावः समाप्तः। पुनः तस्य उपयोगः तेन कर्तुं न शक्यते। अतः भवन्तः एव निर्णयन्तु यत् मां परिणेतुं कः समर्थः इति। तत्रत्याः सर्वे निरुपमायाः सूक्ष्मबुद्धिं श्लाघितवन्तः। अजयेन सह तस्याः विवाहं निर्वर्तितवन्तः च। अजयः स्वसहाय्यं कृतवतोः अग्रजयोः सम्माननं कृतवान्। स्वपुत्राणां वर्धनं दृष्ट्वा जयशीलः अपि नितरां सन्तुष्टः। कथा समाप्ता।